श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे दशोत्तरशततमः सर्गः। रावणशिरसां खण्डनं तौ तदा युध्यमानौ तु समरे रामरावणौ ददृशुः सर्वभूतानि विस्मितेनान्तरात्मना। अर्दयन्तौ तु समरे तयोस्तौ स्यन्दनोत्तमौ परस्परम् अभिक्रुद्धौ परस्परमभिद्रुतौ। परस्परवधे युक्तौ घोररूपौ बभूवतुः मण्डलानि च वीथीश्च गतप्रत्यागतानि च। दर्शयन्तौ बहुविधां सूतसारथ्यजां गतिम्। अर्दयन् रावणं रामः राघवं चापि रावणः गतिवेगं समापन्नौ प्रवर्तननिवर्तने। क्षिपतोः शरजालानि तयोस्तौ स्यन्दनोत्तमौ चेरतुः संयुगमहीं सासारौ जलदौ यथा। दर्शयित्वा तथा तौ तु गतिं बहुविधां रणे परस्परस्याभिमुखौ पुनरेवावतस्थतुः। धुरं धुरेण रथयोः वक्त्रं वक्त्रेण वाजिनां पताकाश्च पताकाभिः समेयुः स्थितयोस्तदा। रावणस्य ततो रामः धनुर्मुक्तैः सितैः शरैः चतुर्भिश्चतुरो दीप्तैः हयान् प्रत्यपसर्पयत्। सक्रोधवशमापन्नः हयानाम् अपसर्पणे मुमोच निशितान् बाणान् राघवाय निशाचरः। सोऽतिविद्धो बलवता दशग्रीवेण राघवः जगामनविकारञ्च न चापि व्यथितोऽभवत्। चिक्षेप च पुनर्बाणान् वज्रपातसमस्वनान् सारथिं वज्रहस्तस्य समुद्दिश्य निशाचरः। मातलेस्तु महावेगाः शरीरे पतिताः शराः न सूक्ष्ममपि सम्मोहं व्यथां वा प्रददुर्युधि। तया धर्षणया क्रुद्धः मातलेः न तथात्मनः चकार शरजालेन राघवः विमुखं रिपुम्। 20, 30, 60 शतशोऽथ सहस्रशः मुमोच राघवो वीरः सायकान् स्यन्दने रिपोः। रावणोऽपि ततः क्रुद्धः रथस्थो राक्षसेश्वरः गदामुसलवर्षेण रामं प्रत्यर्दयद्रणे। तत्प्रवृत्तं महद्युद्धं तुमुलं रोमहर्षणं गदानां मुसलानां च परिघाणां च निस्वनैः शराणां पुङ्खपातैश्च क्षुभिताः सप्तसागराः।
क्षुब्धानां सागराणां च पातालतलवासिनः व्यथिताः पन्नगाः सर्वे दानवाश्च सहस्रशः चकम्पे मेदिनी कृत्स्ना सशैलवनकानना भास्करो निष्प्रभश्चासीत् न ववौ चापि मारुतः ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः चिन्ताम् आपेदिरे सर्वे स किन्नरमहोरगाः स्वस्ति गो ब्राह्मणेभ्योऽस्तु लोकास्तिष्ठन्तु शाश्वताः जयतां राघवः सङ्ख्ये रावणं राक्षसेश्वरम् एवं जपन्तो पश्यन्स्ते देवाः सर्षिगणास्तदा राम रावणयोर्युद्धम् सुघोरं रोमहर्षणम् गन्धर्वाप्सरसां सङ्घाः दृष्ट्वा युद्धम् अनूपमम् गगनं गगनाकारं सागरः सागरोपमः राम रावणयोर्युद्धं राम रावणयोरिव एवं ब्रुवन्तो ददृशुः तद्युद्धं राम रावणम् ततः क्रुद्धो महाबाहुः रघूणां कीर्तिवर्धनः सन्धाय धनुषा रामः क्षुरम् आसीविषोपमम् रावणस्य शिरोच्छिन्दतु श्रीमज्ज्वलितकुण्डलम् तच्छिरः पतितं भूमौ दृष्टं लोकैः त्रिभिः तदा तस्यैव सदृशं चान्यत् रावणस्योत्थितं शिरः तत्क्षिप्रं क्षिप्रहस्तेन रामेण क्षिप्रकारिणा द्वितीयं रावणशिरः छिन्नं संयति सायकैः छिन्नमात्रं तु तच्छीर्षं पुनरन्यत् स्म दृश्यते तदप्यशनिसङ्काशैः छिन्नं रामेण सायकैः एवमेकशतं छिन्नं शिरसां तुल्यवर्चसां न चैव रावणस्यान्तः दृश्यते जीवितक्षये ततः सर्वास्त्रविद्वीरः कौसल्यानन्दवर्धनः मार्गणैः बहुभिः युक्तः चिन्तयामास राघवः मारीचो निहतो यैस्तु खरो यैस्तु सदूषणः क्रौञ्चावने विराधस्तु कबन्धो दण्डकावने यैः सालागिरयो भग्नाः वाली चक्षुभितोऽम्बुधिः त इमे सायकाः सर्वे युद्धे प्रत्यायिका मम किन्नु तत्कारणं येन रावणे मन्दतेजसः इति चिन्तापरश्चासीत् अप्रमत्तश्च संयुगे ववर्ष शरवर्षाणि राघवो रावणोरसि रावणोऽपि ततः क्रुद्धः रथस्थो राक्षसेश्वरः गदामुसलवर्षेण रामं प्रत्यर्दयद्रणे तत्प्रवृत्तं महद्युद्धं तुमुलं रोमहर्षणम् अन्तरिक्षे च भूमौ च
पुनश्च गिरिमूर्धनि देवदानवयक्षाणां पिशाचोरगरक्षसां पश्यतां तन्महद्युद्धं सर्वरात्रम् अवर्तत नैव रात्रं न दिवसं न मुहूर्तं न च क्षणं राम रावणयोर्युद्धं विरामम् उपगच्छति दशरथसुतराक्षसेन्द्रयोः जयमनवेक्ष्य रणे स राघवस्य सुरवररथसारथिर्महान् रणगतमेनमुवाच वाक्यमाशु इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 10,000तमः सर्गः।